ఓం సాయి మాస్టర్ ఓం సాయి మాస్టర్ ఓం సాయి మాస్టర్ ఇరవై ఇరవై నాలుగవ సంవత్సరం నవంబర్ నెల ఇరవై నాలుగవ తేదీ సద్గురుముక్తుల పాద పద్మములకు మన్నవ సత్యం పుష్పాంజలి సమర్పిస్తున్నాడు మిత్రులారా నేను సిద్ధి నుంచి అవుతున్న బాబా సమాజ మందిరం ప్రత్యక్ష ప్రసార దర్శనం చేసుకుంటూ సాయినాథ్ దత్తపాతక నామం స్మరిస్తూ ఉన్నాను మిత్రులారా ఇప్పుడు సమాజ మందిరంలో మధ్యాహ్న హార్తీసాగం జరుగుతున్నది

अन्त्ययरूपावतारा सदवैरावसतो नृपितारा अनुजया तु कुमारा सदा स्वरूपं निरानन्द्र

नमामि श्रुतेशान भास्वं प्रभावं अहम् पावनितं प्रसन्नं प्रभावं नमामिश्वरं सद्गुणं साइनातम सथाम्वे शलमारम् मम देवादिराम स्वदासो ्रह्म साक्षात् स्वयं संभवं राममेवावतीर्णं भवद्दर्शनात् संता प्रकोहं नमामीश्वरं सद्गुरुं सायिनाथम् पाणिभेऽखिलनां सर्वार्धसिद्धिप्रदा युष्मत्पादरजः प्रभावमतुलं धातापि तद्भक्त्या शरणं कृताञ्जलिपुटा सम्प्रापितोऽत्मि प्रभो श्रीमत्सायि परेशपादकमला नान्यश्चरण्यं मम भक्तकामविबुदद्रुमं प्रभुं माययोपहतचित्तशुद्धये चिन्तयाम्यहमहर्निशं मुदा शरत्सुधां सुप्रीतिमप्रकाशम् उपातपत्रम् तव सायिनाथ त्वदीयपादाब्जसमाश्रितानां स्वच्छाययातापमपाकरोतु उपासनादैवतसायिनाथ स्तवैन्मयोपासनिनास्तु तस्त्वम् रमेन्मनो मे तव पादयुग्मे भृङ्गो यदाब्जे मकरन्दलुब्धः अनेकजन्मार्जितपापसंशयो भवेद्भवत्पादसरोजदर्शनात् क्षमस्व सर्वानपराधपुञ्जकान् शीदसायी सद्गुरोदयानि ते श्रीसाईनाथचरणामृतपूनचित्ता तत्तादसेवनरता सततं च भक्त्या संसारजन्यदुरितौ कविनी गतास्ते कैवल्यधामपरमं समवाप्नुवन्ति स्तोत्रमेतत्पटे भक्त्या यो नरस्तन्मना सदा सद्गुरो साईनाथस्य कृपापात्रं भवे ध्रुवम् कर्मजं वा श्रवणनयनजं वा मानसं विदितमवितं वा सर्वमे तत् क्षमस्व जय जय करुणाब्दे श्रीप्रभो सायिनाथ श्रीसच्चिदानन्दसद्गुरु सायिनाथमहाराज की जय सच्चिदानन्दसद्गुरु साइनात् महा